अर्धनारीश्वरस्तोत्रम् चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिकाकुङ्कुमचर्चितायै चितारजः पुञ्जविचर्चिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणक्वणत्कङ्कणनूपुरायै पादाब्जराजफणीनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमालाकलितालकायै कपालमालां कपालमालांकितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अम्बोधरश्यामलकुन्तलायै तटित्प्रभातां रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलाकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्पुरन्महापन्नगभूषणाया शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत्पटेदष्टकमिष्टदम्यो भक्त्या समान्यो भुवि दीर्घजीवी प्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः